కేశవాయ స్వాహ, నారాయణాయ స్వాహ, మాధవాయ స్వాహ, గోవిందాయ నమః. కేశవాయ స్వాహ, నారాయణాయ స్వాహ, మాధవాయ స్వాహ. ఓం గోవిందాయ నమః. ఓం విష్ణవే నమః. ఓం మధుసూదనాయ నమః. ఓం త్రివిక్రమాయ నమః. ఓం వామనాయ నమః. ఓం శ్రీధరాయ నమః. ఓం ఋషికేశవాయ నమః. ఓం పద్మనాభాయ నమః. ఓం దామోదరాయ నమః. ఓం సంకర్షణాయ నమః. ఓం వాసుదేవాయ నమః. ఓం ప్రద్యుమ్నాయ నమః. ఓం ఆనిరుద్ధాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం అదోజయాక్షాయ నమః. ఓం నారసింహాయ నమః. ఓం అచ్యుతాయ నమః. ఓం జనార్దనాయ నమః. ఓం ఉపేంద్రాయ నమః. ఓం హరయే నమః. ఓం శ్రీ కృష్ణాయ నమః. ప్రాణాయామం కరిష్యే. ప్రాణాయామం కరిష్యే. ఓం భూః ఓం భువః ఓం సువః ఓం మహాః ఓం జనః ఓం తపః ఓం సత్య తస్య విదురవరేణ్య భర్గో దేవస్య ధీమహి ధియో యో తన్నో ప్రచోదయాతే. అపోజ్యోతి రసో అమృతం బ్రహ్మ భూర్భువస్సువరో ఇతి సంకల్పస్యం కరిష్యే. ఓం శ్రీ గోవింద గోవింద మమోపాత్త దురితక్షయద్వారా శ్రీ హరణేశ్వర ప్రీతిత్యం శుభ శోభన ముహూర్తే శ్రీ మహావిష్ణు రాజాజ్ఞ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్రీ శ్వేతవరాకల్పే వైవస్వత మన్వంతరే కలియుగే పదమపాదే జంబుద్వీపే భరతవర్షే భరతఖండే సఖాబ్దే మేరోః దక్షిణే అస్మిన్ వర్తమాన వ్యవహారిక చాంద్రమాణేన ప్రభవాది షష్ఠ్యాం సంవత్సరాణా మధ్యే పరాభవనామ సంవత్సరే ఉత్తరాయణే వైశాఖ శుద్ధ ఏకాదశ్యాం శుభతిథో శుభ నక్షత్రే శుభయోగే శుభకరణే ఏవం గుణ విశేషణ విశిష్టాయాం శుభతిథౌ ఓం శ్రీ పరబ్రహ్మ గోత్రోద్భవస్య స్వయం ప్రకాశ జ్ఞాన నామధేయస్య మమ సమస్త పాప నివృత్యం ఆత్మ శుద్ధత్వం మంటప శుద్ధత్వం అస్మాకం వంశానాం దైవ ప్రీతిత్యం ధర్మకార్యే నిమజ్జనాథ భూమండలే చరాచర ప్రాణకోటీనాం క్షేమ సిద్ధత్వ భక్తి జ్ఞాన వైరాగ్యయోగ సిద్ధత్వం ప్రతిబంధ రహిత బ్రహ్మ సాక్షాత్కార జ్ఞాన వైరాగ్యయోగ సిద్ధత్వం శ్రీ సీతాదేవి సమేత శ్రీరామచంద్ర ముద్దిష్ట శ్రీ శ్రీరామచంద్ర పరబ్రహ్మిణే నమః. ఓం శ్రీ సీతారామ కళ్యాణోస్తకాలే అత ఆదిత్య దేవతాభ్యో నమః. ఓం శ్రీ ఆశీర్వదించుకోండి. ఓం శ్రీ మహా గణాధిపాయ నమః. ఓం గంధాంధన పరిమళ గంధం సమర్పయామి, కుంకుమాం సమర్పయామి, అచ్యుతాం సమర్పయామి, సుగంధ ద్రవ్యాణం కరిష్యే, దీపధూప నివేదికం కరిష్యే. ఓం గణత్వం గణపతిగం మవామహే, కవిం కవీనా ఉపమస్తవస్తవ, జ్యేష్ఠరాజం బ్రహ్మణా బ్రహ్మణస్పతః శుక్లాం వరధరం
विष्णु शशिवर्ण चतुर्भुज प्रसन्नवदनं ध्याये सर्व विघ्नोपशान्तये अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्त भक्तानाम् एकदन्त मुपास्महे ओम सुमुखाय नमः ओम कपिलाय नमः ओम लंबोदराय नमः ओम विघ्नराजाय नमः ओम विकटाय नमः ओम धूमकेताय नमः ओम चारुशीलाय नमः ओम निर्मलाय नमः ओम अगवाहनाय नमः ओम कुमारभुरवेय नमः कुमार ब्रह्मचाराय नमः पार्वतीपुत्राय नमः परमेश्वर प्रीतित्याय नमः ओम गणाय नमः ओम सुंदराय नमः ओम पिंगलाय नमः चतुर्भुजाय नमः अगवाहनाय नमः ओम नंजाय नमः ओम राजपुत्राय नमः ओम ज्येष्ठपुत्राय नमः ओम ब्रह्मनिष्ठाय नमः ओम गणक्रीडो ओम गणराज ओम गणाधिपाय नमः ओम भवस्वः तस्सं ऋतुरवरेण्य भर्गो देवस्य धीमहि धिया यो न प्रचोदयाते सहस्र शीर्षभं देव विश्वाक्षं विश्वशम्भुवा आयतनं वेद प्रजामान् पशुमान् आयतनं वेद चन्द्रमान् पशुमान् आयतनं वेद सर्वेषां जातीनां पुरुषाय नमः क्रियाहीनं मंत्रहीनं भट्टहीनं गरिष्ये राजोपचार देवोपचार भट्टोपचार श्रद्धोपचार नित्योपचार मानसोपचार यदोचित शक्त्यानुसार पूजां गरिष्ये कदलीफल नारिकेलं समर्पयामि कदलीफलं नारिकेलं गरिष्यामि नमः दीपधूप निवेदिकं गरिष्ये ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् नमः तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् नमः तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात् महागणाधिपते नानाविध परिमल मंत्र पुष्पं समर्पयामि तदनन्तरे कलशदेवताभ्यो नमः कलशस्थापनाय विद्महे नमः सागराय धीमहि तन्नो कलशं प्रचोदयात् नमः कलशस्थमुखे विष्णुः कंठे रुद्रस्य मातृता मूले तत्र स्थितो ब्रह्मः मध्ये मातुरो गणासुता पुच्छौ तु सागरान् सर्वे सप्तदेवा वसुन्धरा ऋग्वेदो यजुर्वेदो सामवेदो अदर्पणवेदाय नमः अंगैजसहिता कलशान्तृपूजितं गरिष्ये गंगे चेत् यमुने चेत् गोदावरी नर्मदा सिन्धु कावेरी जलेष्वन् सन्निधिं कुरु अयान्तु देव पूजार्थं मम दुरितक्षयद्वारकान् अत्र गायत्री सावित्री शान्तिः पुष्टिकरीश्वरीं गरिष्ये पार्वती परमेश्वर कलशस्थाय नमः ब्रह्मा सरस्वती
कलशदेवताभ्यो नमः लक्ष्मी नृसिंह कलशस्थाय नमः पंचभूतक सप्त ऋषीश्वर अष्टदिक्पालक नक्षत्र नवग्रह कलशाराधनं करिष्ये अस्मिन् कलशे वरुण मावाहयामि स्थापयामि पूजयामि करिष्ये सर्वं श्री महाविष्णुभ्यो नमः धूपमग्रापयामि ओम दशांशं सुगुरोपेतं सुगन्धं सुमनोहरं सकलदेवता नमोस्तुते धूपमग्रापयामि कर्पूर नीराजमनयं करिष्ये ओम अगमार्तन्तु देवानां शमनार्तन्तु रक्षसां गुरुकण्ठानां वंशत्रां देवतात्वानां लाञ्छानमः योपां पुष्पक मन्त्रपुष्पकं करिष्ये वेदान्तमेहं पुरुष महानन्तम् आदित्यवर्णे शबनस्वभारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वाभि वदन्यदास्ते ॐ राजाधिराजाय प्रसख्यसायिने नमो वयं वैश्रवणाय कुर्महे समे कामं कामकामाय मह्यं कामेश्वरो वैश्रवणो ददातु वीराय वैश्रवणाय महाराजाय नमः तत्ब्रह्मा तद्वायु तदात्मा तत्सत्यं तत्सर्वं तत्पुरुषोन्नमिति अन्तर्भैर्मुखेतं करिष्ये पूर्वोक्ता देवाङ्गुण विशेषण विशिष्टाय मम सीताराम कल्याणोत्सवकाले महागणपतिप्रीतित्वं कलशप्रीतित्वं करिष्ये श्रीदेवा वसुदीर्घमा धान्यं संवत्सरं दीर्घमा एकास्मान् भव एकमङ्गलं भव शतमानं भवतु तीव्रपुरुष चप्रतिष्ठति पुण्याहं करिष्ये ॐ पुण्याः दीर्घमायुरस्तु शिवा आपश्यन्तु मस्तु सौमनस्यमस्तु अच्युतं तारिष्टं शान्तु ॐ अच्यता पाच्यता प्रियमेधानो अच्यता अच्यन्तु पुत्रका उत पुरान् अदृष्ट अच्यता अच्यताः भान्तु गन्धद्वारा दुरादर्शां नित्यपुष्टां गणेशिने ईश्वरीः सर्वभूतानां तामिवो पत्वये श्रियम् ॐ गन्धाः पान्तु ॐ आयनेये परायणे दुर्वारोहन्तु पुष्पाणि अद्राक्षे पुण्डरीकाणिके समुद्रस्य गृहे इमे अक्षताः पान्तु आयुष्यमस्तु पुष्पाणि पान्तु सौमङ्गल्यं तास्तु ताम्बूलानि पान्तु ऐश्वर्यमस्तु दक्षिणाः पान्तु बहुदेयमस्तु ॐ शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु स्वस्ति शिवं कर्मास्तु कर्म समृद्धिरस्तु पुत्र समृद्धिरस्तु वेद समृद्धिरस्तु शास्त्र समृद्धिरस्तु धनधान्य समृद्धिरस्तु इष्ट संपदस्तु श्यामंतो घोराणि श्यामंतो पापानि श्यामंतो एदयः प्रथम कलशे शुभानि वर्धतां शिवा ऋतवस्सन्तु शिवा ओषधयस्सन्तु शिवा वनस्पतियस्सन्तु अहोरात्रे शिवे साध्याम् ॐ एतेभ्यो ब्राह्मणोभ्यो नानागोत्रोभ्यो नानानामध्य श्री लक्ष्मीनारायण
महेश्वरादित्यादि नवग्रह स्वरूपो लक्ष्मीनारायण महेश्वरादित्यादि नवग्रह प्रीतिथ्यं स्वस्ति पुण्यावाचक मंत्र जप दक्षिण मनस्सोतः परिमत हिरण्यं तुभ्यमहं संप्रदते नमः नमः ओम शुभगं शुभं तत्सत् पुण्यावाचनं करिष्ये वाद्यं ओम उग्रं वीरं महाबलं उग्रं वीरं महाविष्णु ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युर्नो मृत्युनमाम्यहम् उग्रं वीरं महाविष्णु ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युर्मृत्यु नमाम्यहं स्वाहा रक्षाबंधन देवता यो नमः ओम रक्षाबंधन देवता यो नमः ओम सहस्र नक्षत्र रुद्र यंत्रिष्टो औजस्विता मुग्रवीर इंद्रस्तोमेन पंचदशेन मध्यमितं वाकेन सागरेण रक्षा रक्षा रक्षाबंधन मुहूर्तो मुहूर्तकारिष्ये ओम सहस्र नक्षत्र रुद्र यंत्रिष्टो औजस्विता मुग्रवीर इंद्रस्तोमेन पंचदशेन मध्यमितं वाकेन सागरेण इंद्रस्तोमेन पंचदशेन मध्यमितं वाकेन सागरेण रक्षा रक्षा रक्षाबन्धन मुहूर्तो मुहूर्तस्त्वं करिष्ये अनया ज्ञान वाहनादि षोडशोपचार पूजां करिष्ये विश्वाधास्ते नवाधीषु प्रभा याचकर्मणि ददातु मे दक्षिणहस्ते यजमानस्य वामहस्ते पट्टियातं करिष्ये रक्षाबन्धन देवताभ्यो नमः अथ ध्यानहं करिष्ये ओम श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्य रामनाम वरानने श्रीराम नाम वरानने ओम श्रीरामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नादाय सीताय पतये नमः ओम श्रीरामाय रामचंद्राय रामभद्राय वेदसे रघुनाथाय नादाय
सीताय पतये नमः। ओम श्रीराघवं दशरथात्मजमप्रमेयम् सीतापतिं रघुकुलाङ्गाय रत्नदेव आजानुबाहुमरविन्ददलाय दाक्षं श्रीरामं निशाचर विनाशकरं नमामि। श्रीराघवं दशरथात्मजमप्रमेय सीतापतिं रघुकुलाङ्गाय रत्नदेव आजानुबाहुमरविन्ददलाय दाक्षं श्रीरामं निशाचर विनाशकरं नमामि। सुग्रीवमित्रं परमो पवित्रं सीताकरत्रं नामेकगात्रं कारुण्यपात्रं शतपत्रनेत्रं श्रीरामचन्द्रं सततं नमामि। सुग्रीवमित्रं परमो पवित्रं सीताकरत्रं नामेकगात्रं कारुण्यपात्रं शतपत्रनेत्रं श्रीरामचन्द्रं सततं नमामि। रामाभिरामं नयनाभिरामं वदनाभिरामं सुगुणाभिरामं विश्वक्रामं प्रथमोपग्रामं श्रीरामचन्द्रं शततं नमामि। श्री सीताराम लक्ष्मण भरत शत्रुघ्नाञ्जनेय मावाहयामि स्थापयामि पूजयामि करिष्ये। वाद्यम् यो नारणेमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेवः ओक्तं जिगातु भेषज सन्नो अस्तोद्यपदे संचतुष्पदे ॐ सहस्रशीरुषा पुरुषः सहस्राक्ष सहस्रपादे स भूमि विश्वतो भूत्वा अत्यधिष्ठदशाङ्गुल पुरुष ये वेदकं सर्वं यद्भूतं यज्ञभौय उता उदत्तस्य सानः यदन्ने नातिरोगति एता वानस्य महिमा अतो जायांगाच्छ पुरुषः पादोस्य विश्वभूतानि त्रिपादस्यामृतं दरे त्रिपादोर्धै पुरुषः पादो सेह भवत् पुनः तथो विश्वजिक्रामथ शासन नसने अभि तस्मात् विराड जायत विराजो
अधिपूरुष सजातो अत्यरिच्यथ पश्चाद्भूमि मदो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वथ वसन्तो अस्यासीधाज्यं ग्रीष्म यद्मसर्दभि सप्तान् सासन् परिदयः त्रिसप्तान् सविरकृताः देवा यद्यज्ञन् तन्वाणान् अबद्धन् पुरुषं वसन् तं यज्ञन् बर्हिषि प्रोक्षान् पुरुषन् जातमग्रतः तेन देवा अयाजन्त साध्या ऋषयच्चये तस्मात् दग्ध्या सर्वहुतुः संहृतन् उषधाच्च पशुभान् चक्रे वायव्यान् अरण्यान् ग्रामच्च मे तस्मादग्न्या सर्वहुतुः रुचः सामानि जग्निरे चन्दागं च जग्निरे तस्मात् यजुतस्मादजायतः तस्मादस्मात् अजायन्त एकेषु वयादतः गावोः जग्निरे तस्मात् ज्ञाता अजामयः यत्पुरुषं व्यदतुः कथिताभ्यकल्पयन् मुखं किमस्य बाहुरुपादामुच्येते ब्राह्मणस्य मुखमासीत् बाहु राजान्यकृतः ऊरु तदस्य यद्वैस पद्माघं शुक्रो अजायतः चन्द्रमा मनसो जातः चक्षु सूर्यो अजायतः मुखं इन्द्रक्षाग्निश्च प्राणद्वायुरजायतः नाभ्या आसीदन्तरिक्षं शेषौ समवर्तत पद्माघं भूमिध्वजसोत्रा तथा लोकाघन् आयकल्पान् वेदाहमेधन् पुरुषं महानन्तन् आदित्यभरणे तपनत्वभारे सत्त्वानि रूपाणि विचित्रधीरः नामानि कृत्वापि वदन् यदास्ते दाता पुरस्तात् यमुना जहारः शक्रः प्रविद्वान् सचत्रस्त्रः तथैव विद्यानमृत इह भवति नान्यः पन्था आयनेय विद्यते यज्ञेन यज्ञमयाजन्त देवा तानि धर्माणि पदमन्यासन् देहनाक महीमान च सत्रे यत्र पूर्वे साध्य सन्ति देवाः अद्य सम्भूत पृथवै रसाच्चः विश्वकर्मण समवर्ततादि तस्यान् त्वष्टान् विदद प्रभेति तत्पुरुषस्य विश्वमाजनमग्रे वेदाहमेतान् पुरुषान् महान्तान् आदित्यवर्णं तपसः परस्तात् तमेव विद्यानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापति गर्भ अन्तः अजायमानो बहुता विजायते तस्य धीरा परिजानन्ति यो न मरीचीन पदमिच्छन्ति वेदसः यो देव्यभ्यो आतपतहि यो देवेण पुरोहितः पूर्वो यो देव्यभ्यो जातः
नमो रुचाय ब्रह्मये रुचं ब्रह्म जनयन्त देवा अग्रे तत्ब्रुवन् यस्वैषं ब्रह्मणो विद्या तस्य देवा आसन्नते ईक्षते लक्ष्मैरभक्तौ अहोरात्रे वाचे नक्षत्राणि रूपन् अस्मिन् भातन् इष्टं मनुष्याणाम् आहं मनुष्याणां सर्वं मनुष्याणां सत्यं घोर रणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे सुस्थिरस्तुनः सुस्थिर्मानुषेवः ऊर्ध्वं जिगातु वेशज तन्नो अस्तुभ्यवधे तं चतुष्पदे ॐ शान्ति ॐ शान्ति ॐ शान्तिः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् మోక్షి నాన్న వచ్చాడు లాస్ట్ మాట్లాడేసి ఓం